हरिः ॐ शं नो मित्रः शं वरुणः शं नो भवत्पर्यवा शं नो इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् हरिः ॐ शान्ति शान्तिः सुशान्तिर्भवतु ॐ श्रीलक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ॐ श्रीनीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। नमः सर्वेभ्यो। भवन्तः सर्वे कुशलिनः भवन्ति इति आशा। अद्य अस्माकं श्रीमद्भगवद्गीतायाः उपरि कक्षा वर्तते। महदिदं दिनं वर्तते यत् अद्य मम कृते भवतां समेषाम् उपस्थितिः एकान्तः काम्यः वर्तते। भवन्तः सर्वे यदि सम्यक् रूपेण शृण्वन्ति अवगच्छन्ति तर्हि मम प्रयासः सम्यक् भविष्यति इति अहं कामये। तर्हि आगच्छन्तु अस्मिन् विषये किञ्चित् विचारं प्रस्तौष्यामः। इदानीं श्रीमद्भगवद्गीता उपरि केचन बिन्दवः अत्र प्रस्तुतः, तस्योपरि एकवारं ध्यानं प्रदाय अग्रे सारयामः। तर्हि का नाम श्रीमद्भगवद्गीता? नाम श्रीमद्भगवद्गीता इति श्रवणेन आदौ मनसि किम् आगच्छति? नाम अस्मिन् वाक्ये एव, अस्मिन् शब्दे एव भगवतः साक्षात् उच्चारणम् अत्र विहितः। श्रीमद्भगवद्गीता इति नाम भगवत्सम्बन्धी अथवा भगवता उक्तम् इति कारणेन भगवद्गीता इति प्रसिद्धिः। अवगतं? पुनः गीता इति कथम्? यदि अस्माकं संस्कृते वयं पश्यामः तर्हि गीतम् अस्ति किल नपुंसकलिङ्गे। गीतं, गीते, गीतानि, सुभाषितानि, गीतानि, एवं रूपेण गीतं, गीते, गीतानि। पुनश्च गीता इति कथम् अथवा किमर्थं श्रीमद्भगवद्गीता इति? तर्हि एवं जिज्ञासा आगच्छते सति अहम् एवं चिन्तये, बहुशास्त्रावलोकन कारणेन एवं वक्तुं शक्यते। नाम श्रीमद्भगवद्गीता इति भगवतः साक्षात् मुखनिःसृता वाणी। श्रीमद्भगवतः साक्षात् मुखनिःसृता वाणी, भगवतः मुखनिःसृता वाणी इति कारणेन श्रीमद्भगवद्गीता इति प्रसिद्धिः। यथा भवन्तः सर्वे द्रष्टुं शक्नुवन्ति अत्र भगवतः मुखनिःसृता वाणी। कथमिति? गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मात् विनिःसृता इति साक्षात् महाभारते एव प्राप्यते अयं च श्लोकः। नाम यः गीतां पठति, कीदृशीं गीतां? सुगीताम्, उत्तमरूपेण या गीता साक्षात् भगवतः मुखनिःसृता, तां गीतां तस्याः गीतायाः श्रवणेन अन्येषां शास्त्राणाम् आवश्यकता न वर्तते। किम् अन्यैः शास्त्रविस्तरैः? विस्तृतरूपेण अन्येषां शास्त्राणां पठने को वा लाभः? यदि एकः गीतां पठितवान् तर्हि गीताश्रवणेन, गीतापठनेन अन्यस्य शास्त्रस्य कापि आवश्यकता एव नैव वर्तते। तर्हि यस्याः गीतायाः श्रवणेन अन्येषां शास्त्राणाम् आवश्यकता न भवति। कुतः इत्युक्ते या गीता स्वयं पद्मनाभस्य, स्वयं नारायणस्य, स्वयं विष्णोः साक्षात् मुखपद्मात् विनिःसृता, साक्षात् मुखपद्मात् निःसृताः निर्गताः इति कारणेन भगवतः मुखनिःसृतवाणी इत्यस्मात् कारणात् गीता, श्रीमद्भगवद्गीता इति तत्र वक्तुं शक्यते। तर्हि
यदि एवं रूपेण भवति तर्हि एकवारं पश्यन्तु अत्र किम् अस्ति। भवन्तः सर्वे तु अवगतवन्तः इदानीं किमर्थं श्रीमद्भगवद्गीता इति। तर्हि भगवद्गीतायाः अस्ति नाम कश्चित् वैशिष्ट्यम् इति वयं पश्यामश्चेत् अत्र लिखितं वर्तते वैशिष्ट्यम् एवं रूपेण भवति। अहं विन्दुषः अत्र लिखितवान्, भवन्तः सर्वे पश्यन्तु। यदि पश्यामः श्रीमद्भगवद्गीतायाः अस्ति किञ्चित् वैशिष्ट्यम् अस्ति एव। तर्हि कानि वैशिष्ट्यानि भवन्ति यदि एवं चिन्तयामः तर्हि एवं पश्यन्तु। नाम आदौ अर्थवादः नास्ति इति अत्र लिखितं। तर्हि को नाम अर्थवादः? निन्दाप्रशंसापरकं वाक्यम् अर्थवादः इति किल। नाम मीमांसाशास्त्रे यत्र स्तवनं भवति, यत्र देवतानां कृते स्तुतिः गीयते तद्भवति प्रशंसासूचकम्। एवं च बलिप्रोक्षणादि अथवा निन्दनीयमिति कार्यं भवति तत्र निन्दापरकं वर्तते। तर्हि अर्थवादः नाम निन्दा प्रशंसापरकं वाक्यम् अर्थवादः इति। स च अर्थवादः श्रीमद्भगवद्गीतायां कुत्रापि नैव दृश्यते किल। नाम कस्य प्रशंसा अथवा कस्यापि निन्दा अत्र न क्रियते। विशेषरूपेण स्तुतिगानम् अथवा विशेषरूपेण निन्दागानमपि अत्र न दृश्यते। तर्हि श्रीमद्भगवद्गीतायाः एकं वैशिष्ट्यम् एतत्। तदनन्तरं तत्त्वपरकः ग्रन्थः किल। भवन्तः सर्वे यदि गीतां पश्यन्ति तर्हि वाक्येषु नाम प्रत्येकस्मिन् शब्दे एव तत्त्वं प्राप्यते। प्रत्येकस्मिन् शब्दे तथा तत्त्वं भवति एव। तर्हि तत्त्वपरकग्रन्थः इदम्। अयं च ग्रन्थः तत्त्वपरकः ग्रन्थः। पुनः शास्त्रत्वेन अस्य ग्रहणं। श्रीमद्भगवद्गीता न केवलं गीता, न केवलं पुस्तकं, न केवलं ग्रन्थः, अपि तु साक्षात् शास्त्रत्वेन अस्य ग्रहणं भवति। तर्हि किं नाम शास्त्रं? शास्त्रस्य लक्षणं भवति वा न वा? तर्हि शास्त्रस्य लक्षणं किं? न प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्यते तच्छास्त्र इत्यभिधीयते किल। प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्यते तच्छास्त्रमित्यभिधीयते इति शास्त्रस्य लक्षणं भवति। तर्हि शास्त्रत्वेन अपि श्रीमद्भगवद्गीतायाः ग्रहणं भवति। इतोपि अयं च एकः दार्शनिकग्रन्थः अस्ति। कथमिति उक्ते वयमिति पश्यामः अस्माकं भारतीयदर्शनेषु अस्य स्थानं मूर्धन्यत्वेन कल्पते। मूर्धन्य अत्र नाम स्वस्य किं डिण्डीमः अयं प्रसारयति अयं ग्रन्थः शास्त्रमिदम्। इदं शास्त्रम् अस्य स्वस्य घोषडिण्डिमः सर्वत्र प्रसारयति। किमर्थमिति उक्ते दार्शनिकग्रन्थत्वेन। नाम यानि दर्शनानि अस्माकं भारतीयसंस्कृतौ वयं पश्यामः सर्वेषु दार्शनिकग्रन्थेषु अस्य स्थानं मूर्धन्यं। नाम भवतु वा वेदान्तः, भवन्तु वा द्वैताद्वैत, भवतु वा वैशेषिकन्यायसाङ्ख्ययोग, भवतु वा मीमांसा, सर्वेषु दर्शनेषु अस्य महत्त्वं भजते एव। सर्वेषु दर्शनेषु अस्य स्थानं स्वतन्त्रमेव। तदर्थं दार्शनिकग्रन्थोऽयम्। इतोपि प्रासादिकग्रन्थः। प्रासादिकग्रन्थः इत्युक्ते नाम भगवतः प्रसादत्वेन अस्य ग्रन्थस्य कल्पना। नाम यः भक्तिं करोति भगवत्कृते तस्योपरि भगवतः यथा कृपा भवति तथैव भगवतः साक्षात् मुखनिःसृता वाणी इयं शास्त्रमिदं ग्रन्थोऽयं साक्षात् प्रसादरूपेण भवति। तर्हि भगवतः साक्षात् प्रासादिकग्रन्थः अयं। पुनः
चतुर्वर्गसाधकः अस्माकं चतुर्वर्गः ये वर्तन्ते धर्मार्थकाममोक्षाः तर्हि चतुर्वर्गसाधनम् अस्य कारणेनैव भवति। अस्य ग्रन्थस्य पठनेन साक्षात् चतुर्वर्गाः लभन्ते। कथमित्युक्ते यथा भवन्तः सर्वे ज्ञातवन्तः स्युः नाम श्रीमद्भगवद्गीता इति तस्य आरम्भे ध अस्ति। धर्मक्षेत्रे कुरुक्षेत्रे समवेतः योत्सवः मामकः पाण्डवाश्चैव किमकुर्वत सञ्जय इति प्रथमपदस्य प्रथमः वर्णः भवति ध। पुनश्च अन्तिमश्लोकस्य अन्तिमः रतिर्मम अन्तिमं यत् अक्षरं वर्तते तद् भवति म इति धर्मपर्गग्रन्थं। नाम प्रथमश्लोकस्य प्रथमशब्दस्य प्रथमः वर्णः भवति ध। पुनः अन्तिमस्य श्लोकस्य अन्तिमपदस्य अन्तिमम् अक्षरं यद् वर्तते तद् भवति म। तर्हि धर्म आद्यन्त अक्षरसंयोगेन यः पदः निर्गतः धर्मः इति नाम धतः आरभ्य म पर्यन्तं धर्ममध्ये अयं च ग्रन्थः संश्लिष्टः इति कृत्वा धर्मत्वेन अस्य प्रसिद्धिः। एवमेव धर्मार्थकाममोक्ष चतुर्वर्गफलप्राप्तिपरकं ग्रन्थमिदम् अयं च ग्रन्थः शास्त्रमिदं। पुनः धर्मप्रतिपादकः इति उक्तमेव। पुनः वैज्ञानिकी अयं च ग्रन्थः वैज्ञानिकः शास्त्रमिदं वैज्ञानिकं वाणी इयं वैज्ञानिकी। भवन्तः यत्र कुत्रापि वा गच्छन्तु अस्माकं देशे विदेशे वा अस्य ग्रन्थस्य महत्त्वं मूर्धन्यस्थानं कल्पते। अस्य ग्रन्थस्य घोषरेण्डिमः सर्वत्र प्रचारितः वैज्ञानिकरूपेण। कोप आगच्छतु नाम कस्मिन् विभागे भवतु कोऽपि नाम कस्यापि विभागे वैज्ञानिकः भवतु अस्य ग्रन्थस्य खण्डनं कर्तुं न शक्नोति। अस्य ग्रन्थस्य निवारणमपि कर्तुं न शक्नोति। अमं च ग्रन्थं निवारयितुं तस्य सामर्थ्यमेव नास्ति। अस्य ग्रन्थस्य खण्डनम् अथवा अस्य ग्रन्थस्य निराकरणम्, अस्य ग्रन्थस्य पुनरेव लेखनम्, अस्य ग्रन्थस्य अशुद्धि कल्पनं कर्तुमिव न शक्यते। अयं च ग्रन्थः साक्षात् वैज्ञानिकः। सर्वेपि वैज्ञानिकाः अङ्गीकुर्वन्ति। न केवलं वैज्ञानिकाः, मनोवैज्ञानिकाः, भाषाविज्ञेतारः, सर्वेपि भाषाविज्ञेतारः भवन्तु अथवा दार्शनिकाः भवन्तु अथवा वैज्ञानिकाः भवन्तु अथवा मनोवैज्ञानिकाः भवन्तु अथवा भेषजवैज्ञानिकाः भवन्तु, ये केऽपि भवन्तु, नाम अत्र निवारयितुं न शक्यते। अमुं च ग्रन्थं निवारयितुं न शक्यते। अयं च ग्रन्थः सर्वेषु महत्त्वम् आवहति। पुनः कालजयी इत्युक्ते बहुकालं यावत् नाम यदि वयं पश्यामः तर्हि द्वापरकालादारभ्य कलियुगं यावत् अस्माकं भारतीयपरम्परां यदि पश्यामः द्वापरयुगात् अद्यावधि प्रचलति अयं च ग्रन्थः। अग्रिमे एव प्रचलिष्यति इति विश्वासः। किमर्थमित्युक्ते कालजयी ग्रन्थः अयम्। अस्य कालः सीमितः नास्ति। परिमिते काले अस्य ग्रन्थस्य पुष्टिः कर्तुं नैव शक्यते। किमर्थमित्युक्ते अयं च ग्रन्थः कालजयी भवति। बहुकालादारभ्य अद्यावधि प्रचलति, अग्रिमे अपि प्रचलिष्यति, आगामिनि काले अपि प्रचलिष्यति। वयमपि पठामः, अस्माकं पुत्रः पौत्राः अपि अवश्यं पठिष्यन्ति। अस्य ग्रन्थस्य कोऽपि कालः न निर्दिष्टः। तदर्थं कालजयी पुस्तकमिदं, कालजयी ग्रन्थः अयम्। एवं रूपेण अस्याः श्रीमद्भगवद्गीतायाः इति ग्रन्थरूपेण विचारयामः, यदि शास्त्ररूपेण विचारयामः चेत् एवं रूपेण तस्य कानिचन वैशिष्ट्यानि यदि प्रतिपादितानि। पुनश्च अग्रे यदि गच्छामः तर्हि श्रीमद्भगवद्गीता इति यः खण्डः स च खण्डः कुतः आगतः इति कृते महाभारतं नाम अस्माकं भारतीयपरम्परायां भारतीयसंस्कृतौ च संस्कृतसाहित्ये महाकाव्यं यत् वर्तते तेषु महाकाव्यद्वयं प्रसिद्धं रामायणं महाभारतं चेति।
तस्य महाभारतस्य अंशरूपेण तस्य महाभारतस्य खण्डरूपेण अस्य प्रसिद्धिः। तर्हि महाभारते ये 18 खण्डाः वर्तन्ते, पर्वाः वा पर्वाणि सरि 18 पर्वाणि भवन्ति, तेषु भीष्मपर्वणि एव किल भीष्मपर्वणि श्रीमद्भगवद्गीता प्राप्यते। तर्हि महाभारते 18 पर्वणि भवन्ति किल, तेषु तेषु पर्वेषु यद् भीष्मपर्वं वर्तते तस्मिन्नेव भीष्मपर्वे अस्य श्रीमद्भगवद्गीतायाः प्राप्तिः संलक्ष्यते। तर्हि यदि एवं पश्यामः तर्हि श्रीमद्भगवद्गीतायाः इतोपि वैशिष्ट्यं केनापि कथितं वर्तते, महाभारते एव द्रष्टुं शक्यते। नाम यत्र उपनिषत् साक्षात् गावः, गोदोहनकारी गोपालः साक्षात् भगवान् श्रीकृष्णः, तत्र वत्सारूपेण सब्यसाची अर्जुनः, एवं भक्ताः भवन्ति, सुधीजनाः भवन्ति, भोक्तारः, एवं साक्षात् दुग्धं भवति गीतामृतं। तर्हि अन्यस्य आवश्यकता का? यथा महाभारते द्रष्टुं शक्यते, सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सा सुधीभोक्ता दुग्धं गीतामृतं महत्। नाम यत्र उपनिषत् गावः भवन्ति, गोदोहनकारी गोपालः भवति साक्षात् श्रीकृष्णः, पार्थः सभ्यसाची अर्जुनः भवति वत्सा, एवं भक्ताः भवन्ति, सुधीजनाः भवन्ति, भोक्तारः, यत्र दुग्धं भवति साक्षात् गीतामृतं। तर्हि अन्यस्य आवश्यकता नास्ति। तर्हि भवन्तः एव चिन्तयन्तु, अस्याः गीतायाः महत्त्वं कीदृशं वर्तते, वैशिष्ट्यं कीदृशं वर्तते, सर्वेषु वैलक्षण्यं किमर्थं वर्तते। तर्हि एवं रूपेण श्रीमद्भगवद्गीता अस्माकं भारतीयसंस्कृतसाहित्ये परिपुष्टस्थानमलङ्करोति। इतोपि भवन्तः यदि पश्यन्ति तर्हि द्रष्टुं शक्यते, प्रस्थानत्रयी इति अपरा बिन्दुः वर्तते, अपरः बिन्दुः वर्तते प्रस्थानत्रयी। तर्हि प्रस्थानं सर्वे ज्ञातवन्तः। तत्र अस्माकं दर्शनसाहित्ये संस्कृतसाहित्ये प्रस्थानत्रयं रूपेण, प्रस्थानत्रयं केत श्रुतिप्रस्थानं, कानि च तानि इति युक्ते श्रुतिप्रस्थानं, स्मृतिप्रस्थानं, न्यायप्रस्थानमिति सर्वे ज्ञातवन्तः स्युः। नाम श्रुति स्मृति न्यायप्रस्थानं। श्रुतिप्रस्थाने कस्य अन्तर्भावः, नाम कस्य ग्रहणं भवति, नाम अस्माकम् उपनिषत्शास्त्रस्य। उपनिषत् यः साक्षात् ऋषिनिर्गताः, ऋषीणां मुखनिस्सृत या वाणी वर्तते सा भवति उपनिषत्। तत्र साक्षात् ईश्वरस्य नाम ब्रह्मणः प्रतिपादनं क्रियते, जीवब्रह्मणोः अभेदः कल्पते, तद्भवति उपनिषत्। तर्हि तद्भवति श्रुतिप्रस्थानं। श्रुतिमात्रे नाम केवल श्रवणमात्रेण एव अवगमनं भवति इति कृत्वा श्रुतित्वेन तस्य प्रसिद्धिः। तर्हि श्रुतिवाक्यं वेदवाक्यं तद्भवति उपनिषदवाक्यं, तद्भवति श्रुतिप्रस्थानं। पुनश्च न्यायप्रस्थानमिति कस्य ग्रहणं, नाम महर्षि वादरायणप्रणीतं वेदव्यासप्रणीतं ब्रह्मसूत्रम् इति न्यायप्रस्थानत्वेन तस्य स्थितिः। तत्र जीवब्रह्मणोः अभेदः तद्भवतु द्वैतवेदान्तरीत्या, अद्वैतवेदान्तरीत्या, विशिष्टाद्वैतवेदान्तरीत्या। वेदान्तस्य ये विभागाः वर्तन्ते तेषां कृते ब्रह्मसूत्रं केवलं वेदान्तविभागानां कृते नास्ति, अस्माकं भारतीयानां कृते सर्वेषु दर्शनेषु स्वस्य स्वतन्त्रं स्थानम् आवहति ब्रह्मसूत्रग्रन्थः। तर्हि ग्रन्थोऽयं महत्तमं वर्तते। ग्रन्थस्य पठनेन जीवब्रह्मणोः अभेदज्ञानं यत् वर्तते तस्य पुष्टिः जायते। तर्हि न्यायप्रस्थानत्वेन महर्षिवादरायण वेदव्यासकृतं ब्रह्मसूत्रस्य ग्रहणं भवति। अपरं यत् प्रस्थानं वर्तते तद्भवति स्मृतिप्रस्थानं। श्रुतिप्रस्थानं भवता ज्ञायते, नाम उपनिषत्
पुनः न्यायप्रस्थानमिदानीम् उक्तं वर्तते, नाम ब्रह्मसूत्रमिति। अन्तिमं यद् प्रस्थानं वर्तते तद् भवति स्मृतिप्रस्थानम्। अस्मिन्नेव प्रस्थाने नाम स्मृतिप्रस्थाने अस्याः एव श्रीमद्भगवद्गीतायाः एव अन्तर्भावः। नाम स्मृतिप्रस्थानमिति कथने सति श्रीमद्भगवद्गीता इति साक्षात् मनसि आगच्छति। नाम श्रीमद्भगवद्गीतायाः स्मृतिप्रस्थानत्वेन सर्वत्र प्रसिद्धिः, सर्वत्र अस्य स्थितिः अस्याः श्रीमद्भगवद्गीतायाः। तर्हि श्रुतिप्रस्थानं नाम उपनिषत्प्रस्थानं, स्मृतिप्रस्थानं नाम श्रीमद्भगवद्गीता, पुनश्च न्यायप्रस्थानत्वेन ब्रह्मसूत्रम् इति प्रस्थानत्रयी इत्यस्य कथने स्मृतिप्रस्थानस्य अन्तर्भावरूपेण श्रीमद्भगवद्गीतायाः स्थानं वर्तते। अस्याः अपरं नाम नाम श्रीमद्भगवद्गीतायाः अपरं नाम भवति ब्रह्मविद्या। यतः साक्षात् पद्मनाभस्य मुखादेव विनिसृता इति कारणात् साक्षात् ब्रह्म यां च वाणीम् अस्माकं कृते आदिष्टाः तासां वाणीनां समाहारः यत्र क्रियते, तासां वाणीनां संलग्नं यत्र क्रियते तच्च शास्त्रं भवति श्रीमद्भगवद्गीता, नाम साक्षात् ब्रह्मविद्या। यस्याः विद्यायाः ग्रहणेन साक्षात् ब्रह्मोपलब्धिः भवति। मया पूर्वमुक्तं वर्तते, नाम अयं च ग्रन्थः अर्थवादपरकः नास्ति, कस्यापि प्रशंसा कस्यापि निन्दाः अत्र न भजते। केवलं ब्रह्मणः, साक्षात् ब्रह्मणः परमेश्वरस्य एव अत्र ज्ञानं क्रियते। तदर्थं ब्रह्मविद्या। यां च विद्यां प्राप्त्यनन्तरं न कस्यापि अन्यस्य आवश्यकता वर्तते। साक्षात् परमानन्दप्राप्तिर्भवति, साक्षात् ब्रह्मप्राप्तिर्जायते। ब्रह्मस्य साक्षात् मुखनिस्सृता इयं च वाणी ब्रह्मविद्यात्वेन कल्पते। तर्हि श्रीमद्भगवद्गीतायाः अपरं नाम अस्ति ब्रह्मविद्या। पुनश्च यत्र भवन्तः द्रष्टुं शक्नुवन्ति, श्रीमद्भगवद्गीता पूर्वमुक्तं मया महाभारतस्य भीष्मपर्वणि वर्तते। तर्हि भीष्मपर्वणि 117 नाम 17+100 तत्र अध्यायाः वर्तन्ते। तत्र 25 अध्यायादारभ्य 42 अध्यायं यावत् 25 अध्यायात् आरभ्य 42 अध्यायं यावत् भीष्मपर्वणि ये अध्यायाः आदिष्टाः, ये अध्यायाः तत्र वर्णिताः, 25 अध्यायादारभ्य 42 अध्यायं यावत् नाम 18 अध्यायाः, ते च अध्यायाः अत्र श्रीमद्भगवद्गीतात्वेन तस्य प्रसिद्धिः तेषाम्। नाम 25 अध्यायादारभ्य 42 अध्यायं यावत् 25 अध्यायादारभ्य 42 अध्यायं यावत् ये 18 अध्यायाः वर्तन्ते, ते 18 अध्यायाः श्रीमद्भगवद्गीता इति त्वेन कथ्यते। अत्र अध्यायाः वर्तन्ते 18। अस्यां गीतायां समुदायश्लोकाः आहत्य श्लोकाः भवन्ति 700 नाम 700 700 श्लोकाः। पुनः तेषु श्लोकेषु 700 ये श्लोकाः वर्तन्ते, तेषु श्लोकेषु 645 नाम 45 इति कृत्वा 645 इति श्लोकाः भवन्ति अनुष्टुप्कृतेन। पुनश्च 55 श्लोकाः वर्तन्ते त्रिष्टुप्कृतेन। कदाचित् परीक्षायाम् आगच्छति चेत् एकवारं पश्यन्तु, सर्वे अवलोकयन्तु। 700 समुदायश्लोकाः वर्तन्ते, तेषु श्लोकेषु अनुष्टुप्वृत्तेनाधारित 645 श्लोकाः वर्तन्ते। एवं रूपेण त्रिष्टुप्वृत्तेन आधारितानां श्लोकानां संख्या 55 अथवा 55 इति वर्तन्ते। अस्माकं
श्रीमद्भगवद्गीतायां ये च अध्यायाः 18 अध्यायाः वर्तन्ते ते अध्यायाः योगनामेन उच्चारिताः अथवा कथिताः। योगः यथा 18 अध्यायस्य नाम भवन्तः एकवारं पश्यन्तु। प्रथमः अध्यायस्य नाम अर्जुनविषादयोगः, यत्र 46 श्लोकाः वर्तन्ते। एवं रूपेण अद्य सारणी दीयते। अर्जुनविषादयोगः 46 श्लोकाः, पुनश्च साङ्ख्ययोगः 72 श्लोकाः, पुनश्च कर्मयोगः, एवं रूपेण ज्ञानकर्मसन्न्यासयोगः, कर्मसन्न्यासयोगः, ध्यानयोगः, ज्ञानविज्ञानयोगः, अक्षरब्रह्मयोगः, राजविद्या अर्थात् राजगुह्ययोगः, पुनश्च विभूतिविस्तारयोगः, विश्वरूपदर्शनयोगः, भक्तियोगः, क्षेत्रक्षेत्रज्ञविभागयोगः, गुणत्रयविभागयोगः, पुरुषोत्तमयोगः, दैवासुरसम्पद्विभागयोगः, श्रद्धात्रयविभागयोगः, एवं रूपेण मोक्षसंन्यासयोगः इति एवं रूपेण 18 अध्यायाः अत्र परिकल्पिताः। सर्वस्मिन् अध्याये श्लोकाः अपि निर्दिष्टाः अत्र दीयन्ते। एकवारम् अवलोकयन्तु। पुनश्च तत्र मया उक्तं पूर्वं, नाम प्रत्येके अध्यायाः प्रत्येके अध्यायाः किं भवन्ति नाम योगत्वेन कथितः। यथा अर्जुनविषादयोगः, साङ्ख्ययोगः, यथा महाभारते पर्वमिति उक्तं, रामायणे काण्डमिति उक्तम्, एवं रूपेण श्रीमद्भगवद्गीतायाः अध्यायाः योगः माध्यमेन विभक्ताः भवन्ति। तर्हि को नाम योगः? अत्र योगशब्दस्य को अर्थः इति एवं रूपेण विचारयामश्चेत् अत्र द्रष्टुं शक्यते। योगः अत्र धातुत्रयेण वयं विचारयितुं शक्यन्ते। कथमिति? प्रथमः यः धातुः भवति तद् भवति युजिर् योगे इति धातुः। युजिर् योगे, यस्य अर्थः भवति समरूपपरमात्मना सह। योगे किल, योग नाम सह, संश्लिष्टः सह, समरूपपरमात्मना सह इति युजिर् योगे धातुः। तस्य उदाहरणरूपेण वयं द्रष्टुं शक्यते। 6 अध्यायस्य 20 श्लोकः। यत्रोपरमते चित्तं निरुद्धं योगसेवया। यथा महर्षि पतञ्जलिना उक्तं वर्तते, योगश्चित्तवृत्तिनिरोधः किल, तदैव अत्र उक्तं वर्तते चित्तं निरुद्धं, चित्तवृत्तिनिरोधः किल, चित्तं निरुद्धं योगसेवया, चित्तवृत्तिर्निरोधः योगः इति पतञ्जलिना उक्तं किल। तद्वदेव अत्रापि उल्लिखितं वर्तते, यत्रोपरमते चित्तं निरुद्धं योगसेवया। अत्र युजिर् योगे इति प्रथमः धातुः, समरूपपरमात्मना सह इति अर्थेन इति अर्थः तत्र। पुनश्च द्वितीयः यः अर्थः वर्तते तद्भवति युज् संयमने इति धातुः। संयमने, संयमनं नाम अत्र प्रिण्टिङ्ग् मिस्टेक् अस्ति, नाम लिखनत्रुटिः। अत्र ययम्मनः इति अत्र लिखितमस्ति, परन्तु अयं च भवति संयमनमिति। यस्य अर्थः भवति नाम सामर्थ्यं, शक्तिः, पराकाष्ठा, सामर्थ्यं। युज् संयमने इति धातुः। अस्य उदाहरणं वर्तते 9 अध्यायस्य 5 श्लोकः। पश्य मे योगमैश्वरं, पश्य मे योगम् ऐश्वरं नाम संयमने इति धातोः योगशब्दस्य निष्पत्तिः। पुनश्च अपरः अन्तिमः यद् वर्तते, अन्तिमः इति वक्तुं न शक्यते। एवं रूपेण नाम समालोचकाः ये वर्तन्ते, टीकाकाराः ये वर्तन्ते, तत् संगृह्य एवं रूपेण बहवः ते तत्रापि निर्दिष्टाः लिखिताः वर्तन्ते। तेषु अहं नाम अत्र धातुत्रयमिति स्वीकृतः मया। आदौ तु भवति युजर् योगे इति धातुः, पुनश्च युज् संयमने इति धातुः, पुनश्च युज् समाधौ इति धातुः। युज् यः धातुः वर्तते तत् समाधि अर्थेपि अत्र परिकल्पयितुं शक्यते। समाधिः अथवा स्थिरता, स्थिरता समाधिः। एवं रूपेण तत्र धातुत्रयेण योगशब्दस्य निष्पत्तिः। एवं रूपेण अवगच्छामः योगशब्दस्य प्रयोगः किमर्थं तत्र क्रियते। यदि एवं रूपेण पश्यामः तर्हि सर्वाधिकाः श्लोकाः यस्मिन् अध्याये वर्तते स च अध्यायः भवति अन्तिमः अध्यायः। 18 अध्यायः परीक्षायां कदाचित् आगच्छति। नाम सर्वाधिकाः श्लोकाः श्रीमद्भगवद्गीतायाः कस्मिन् अध्याये वर्तते तद्भवति अन्तिमः अध्यायः, 18 अध्यायः। तत्र 78 श्लोकाः तत्र वर्तन्ते। पुनश्च सर्वनिम्नश्लोकाः इति वक्तुं न शक्यते। किमर्थमित्युक्ते तत्र अध्यायत्रये
एव विंशतिः विंशति अध्यायद्वये एव विंशतिः विंशतिः अत्र तत्र पश्यन्तु एकवारं द्वादश द्वादश अध्याये 20 श्लोकाः पुनश्च षोडश अध्याये नाम 15 अध्याये एव 20 श्लोकाः वर्तन्ते। तर्हि सर्वनिम्नश्लोकाः इति वक्तुं न शक्यते, परन्तु सर्वाधिकाः श्लोकाः वर्तन्ते 18 अध्याये 78 नम्बर् श्लोकाः। पुनश्च 20 नाम 12 अध्याये 20 श्लोकाः, एवं रूपेण षोडशाध्याये अपि 15 अध्याये अपि 20 श्लोकाः द्रष्टुं शक्यन्ते। 15 अध्याय एवं रूपेण 12 अध्याय 12 तथा 15 20 श्लोकाः द्रष्टुं शक्यन्ते। एवं रूपेण पुनश्च यदि श्रीमद्भगवद्गीतायाः वैशिष्ट्यं द्रष्टुं शक्नुवन्ति तर्हि पश्यन्तु एकवारं। तत्र महाभारते लिखितं वर्तते सर्वशास्त्रमयी गीता नाम अन्तिमे ये त्रयः नाम बिन्दवः अत्र संगृहीताः तच्च नाम परीक्षायाम् आगच्छति कदाचित्, नाम मया दृष्टं वर्तते तत्र प्रश्नावल्याम् अपि एते प्रश्नाः आगताः। पुनश्च परीक्षायाम् अपि पूर्वमेव याः च परीक्षाः तत्र समापिताः तासु परीक्षासु एव एते प्रश्नाः आगच्छन्ति। नाम सर्वशास्त्रमयी गीता इति कुत्र उल्लिखितं वर्तते, कुतः प्राप्यते वाक्यमिदं, तर्हि अस्य उत्तरं भवति महाभारते एव प्राप्यते। सर्वशास्त्रमयी गीता इति महाभारते एव प्राप्तुं शक्यते। पुनश्च सर्ववेदमयी गीता इति कुतः लभ्यते, कुत्र प्राप्यते इति प्रश्ने सति तस्य उत्तरं भवति स्कन्दपुराणे। एतत् नोट् कुर्वन्तु। नाम यद् वाक्यं वर्तते अत्र सर्वशास्त्रमयी गीता, सर्ववेदमयी गीता, पुनश्च गीताश्रये अहं तिष्ठामि, गीता मे चोत्तमं गृहम्, एतत्त्रयं। पुनश्च उपरि अपि वर्तते एतत् गीतासु गीता कर्तव्या यदस्ति, सर्वोपनिषदो गावो, एते प्रश्नेषु आगच्छन्ति अवश्यं। तर्हि सर्वशास्त्रमयी गीता इति महाभारते प्राप्यते, सर्ववेदमयी गीता इति स्कन्दपुराणे प्राप्यते, पुनश्च गीताश्रयेऽहं तिष्ठामि, गीता मे चोत्तमं गृहम् इति कुतः लभ्यते, नाम वराहपुराणे लभ्यते। वराहपुराणे अस्य प्रयोगः क्रियते। गीताश्रयेऽहं तिष्ठामि, गीता मे चोत्तमं गृहम् इति वराहपुराणे द्रष्टुं शक्यते। सर्ववेदमयी गीता इति स्कन्दपुराणे अस्ति, सर्वशास्त्रमयी गीता इति महाभारते विद्यते। उपरि श्लोकद्वयमपि महाभारते एव प्राप्तुं शक्यते। गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः, या स्वयं पद्मनाभस्य मुखपद्मात् विनिसृता। पुनश्च सर्वोपनिषदो गावो, दोग्धा गोपालनन्दनः, पार्थो वत्सा सुधीभोक्ता, दुग्धं गीतामृतं महत्, दुग्धं गीतामृतं महत् इति महाभारते त्रयमस्ति। गीतासु गीता कर्तव्या, सर्वोपनिषदो गाम, पुनश्च सर्वशास्त्रमयी गीता, एते भवन्ति महाभारते। पुनश्च स्कन्दपुराणे अस्ति सर्ववेदमयी गीता, पुनश्च वराहपुराणे अस्ति गीताश्रयेऽहं तिष्ठामि, गीता मे चोत्तमं गृहम्। एवं रूपेण श्रीमद्भगवद्गीतायाः वैशिष्ट्यं द्रष्टुं शक्यते। इतोपि श्रीमद्भगवद्गीतायाः आधारेण तत्र भाष्याणि अपि रचितानि। तर्हि कानि तानि भाष्याणि इति एकवारं पश्यामः। तर्हि अत्र भवन्तः द्रष्टुं शक्नुवन्ति, अत्र भवतां समक्षं मम प्रयासः यः कृतः तद् भवन्तः सर्वे अवलोकयन्तु। नाम श्रीमद्भगवद्गीतायाः उपरि एते महापुरुषाः एते श्रीमन्तः स्वस्य भाष्यं विलिख्य गतवन्तः। श्रीमत्शङ्कराचार्यस्य भाष्यं भवति गीताभाष्यं, द्वयोः, श्रीमत्शङ्कराचार्यस्य पुनश्च श्रीमद्रामानुजाचार्यस्य, द्वयोः अपि गीताभाष्यं, गीतायाः उपरि यं भाष्यं विहितं तस्य नाम वर्तते गीताभाष्यं। पुनः मधुसूदनसरस्वतिना यं भाष्यं मधुसूदनसरस्वतिना यत् भाष्यं लिखितं तस्यार्थः तस्य नाम भवति गूढार्थदीपिका। गूढार्थदीपिका गूढार्थदीपिका कस्य कृतिः यदि प्रश्नमागच्छति चेत्
उत्तरं भवति मधुसूदनसरस्वती। मधुसूदनसरस्वतिना यद् भाष्यं रचितं तस्य नाम भवति गूढार्थदीपिका। पुनश्च अपरः श्रीधरस्वामिः तस्य कृतिः वा तेषां कृतिः भवति सुबोधिनी। अवगतं किल? श्रीधरस्वामिनः भाष्यं वर्तते श्रीमद्भगवद्गीतायामुपरि सुबोधिनी। एते भवन्ति नाम प्राक्तनाः। इदानीम् अर्वाचीनेषु बालगङ्गाधरतिलकः एवं रूपेण महात्मागान्धिनः स्थानम् अवश्यं स्मर्तव्यं भवति। तर्हि बालगङ्गाधरतिलकः महोदयैः यत् भाष्यं विहितं तस्य नाम भवति गीतारहस्यम्। एकवारं पश्यन्तु, बालगङ्गाधरतिलकः तैः यत् भाष्यं वर्णितं तस्य भाष्यस्य नाम भवति गीतारहस्यम्। एवं रूपेण महात्मागान्धिमहोदयैः यत् भाष्यं भाषितं तस्य नाम वर्तते अनासक्तियोगः। अयं च श्लोकः नाम बहुत्र दृश्यते मया पूर्वम्। अनासक्तियोगः इति भाष्यं श्रीमद्भगवद्गीतायाः उपरि केन भणितं, केन रचितं? तर्हि महात्मागान्धिः इति तस्य उत्तरं भवति। तर्हि एकवारं पश्यन्तु, गीताभाष्यमिति यत् भाष्यं वर्तते श्रीमद्भगवद्गीतायामुपरि गीताभाष्यं तस्य आचार्यद्वयोः कृतिः वर्तते। श्रीमत्शङ्कराचार्यस्य एवं श्रीमद्रामानुजाचार्यस्य द्वयोः आचार्ययोः भाष्यं भवति गीताभाष्यं। पुनश्च मधुसूदनसरस्वतिना यत् भाष्यं विहितं तस्य नाम भवति गूढार्थदीपिका। श्रीधरस्वामिनः कृति वर्तते सुबोधिनी। बालगङ्गाधरतिलकमहोदयैः यत् भाष्यं रचितं तस्य नाम गीतारहस्यं। पुनश्च महात्मागान्धिना या कृतिः वर्तते तस्य नाम अस्ति अनासक्तियोगः। एवं रूपेण श्रीमद्भगवद्गीतायाः कश्चन परिचयः अत्र दत्तः वर्तते। तर्हि अवलोकयन्तु, पठन्तु सर्वे। पुनश्च यदि कुत्रापि मम त्रुटिः अस्ति चेत् मार्जयन्तु। इतोपि किं करणीयमस्ति इति एकवारं माम् आदिशन्तु। पुनर्मिलामः इति उक्त्वा विरम्यतेयं जनः। विरमामि विस्तरात्। धन्यवादः। नमस्ते। जय जगन्नाथ।